सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। 1873 घटना एषा। राजप्रतिनिधिः लार्ड् नार्थ्बुक् नाम कदाचित् स्वामिनः दयानन्दस्य मेलनम् अभिलषितवान्। लार्डे बिशप् नामा जनः एतत् मेलनं व्यवस्थापितवान् आसीत्। राजप्रतिनिधिना योग्यः एव सत्कारः व्यवस्थापितः आसीत्। सत्कारस्य अन्ते सः अवदत्, दयानन्दवर्य, भवान् समग्रे भारते सञ्चरन् धर्मप्रचारं करोति इति श्रूयते। स्वधर्मप्रतिपादनावसरे अन्यतमस्य खण्डनम् अपि करणीयमेव भवति। अतः अन्यमतीयाः भवद्विषये असन्तुष्टाः स्युः अपि। किं भवतः सुरक्षाविषये अस्माभिः अवधातव्यम् इति? न कापि आवश्यकता तस्य। स्वरक्षणे अहं समर्थः अस्मि एव। अन्यच्च एतस्य कार्यस्य विषये अधिकं चिन्तनं न करोमि अहं। धर्मप्रचारविषये न कापि बाधा दृश्यते। दयानन्दवर्यः समन्दहासम् अवदत्। भवतः बाधा न कापि दृश्यते यत् तत्र अस्माकं शासनमेव कारणम्। अतः अस्मच्छासनविषये कृतज्ञताभावः वोढव्यः भवता। राजप्रतिनिधिः गर्वभावेन अवदत्। तदा दयानन्दवर्यः गाम्भीर्येण अवदत्, किमर्थं कृतज्ञताभावः ओढव्यः अस्माभिः? मम प्रबला इच्छा यत् भारतं सर्वेषु क्षेत्रेषु प्रगतिं समृद्धिं च प्राप्नुयात् इति। किन्तु यावत् भारतं पारतन्त्र्यम् अनुभवेत् तावत् एतत् गगनकुसुमायेत। भारतं दास्यात् मुक्तिं प्राप्य स्वतन्त्रं भवेत् इति मम इच्छा। अतः एतदवसरे भवन्तम् अहं सविनयं स्मारयितुमिच्छामि यत् भवन्तः यदि सगौरवं भारतं त्यजेयुः तर्हि एव गौरवं प्राप्येत इति। जनानाम् इच्छां दमयित्वा दीर्घकालं यावत् शासनस्य अनुवर्तनं न शक्येत एव इति। एतत् निर्भयं वचनं श्रुत्वा राजप्रतिनिधिः क्षणं यावत् आश्चर्येण स्तब्धः। सः दयानन्दवर्यस्य मुखं निर्निमेषम् अपश्यत्।